सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् अज्ञानान्तर्गगनपतिताने आत्मविद्योपदेशैः त्रातुं लोकान् भवधमशिखा तापपापश्यमानान् मुक्त्वा मौनं वटविडपिनो मूलतो निष्पतन्ति शम्भो मूर्तिः चरति भुवने सर्ववेदान्तवेद्याय प्रकाशैकस्वरूपिणे धृतश्रीभगवत्पाद हृदये ब्रह्मणे नमः। अस्ति केरलदेश श्रीः पूर्णानामतरङ्गिणी पूर्णा पुण्यजलैः रम्या परितः श्यामलैः वनैः अनुपूर्णं शुभो ग्रामः कालटीग्रामगीष्पतेः वेदशास्त्रविदामासि भूसुराणां निवासभूः सौम्यः शिवगुरुभूतेषु द्विजराजो व्यराजत सुतो विद्याधिराजस्य नक्षत्रे शिवचन्द्रमाः अरुन्धतीव कल्याणि वसिष्ठस्य महात्मनः आर्याम्बातस्य पत्नीमासीत् पतिमेवारुन्धती इष्टानवाप्तेः पुण्यानां कर्मणां चरणादपि शिवमुद्दिश्य पुत्रार्थं तीव्रं तौ तपःसितौ याते बहुविधे काले प्रसन्नः परमेश्वरः स्वप्ने जगादकामो वां सेष्यतीति स्फुटं वचः एवमाश्वासितायाम्ब ध्यायन्ती मनसा शिवं सुलग्ने सुशुभे पुत्रं त्रिविक्रमम् इवादितिः सुलग्ने सुशुभे पुत्रं त्रिविक्रमम् इवादितिः अनसूया महाभाग दत्तात्रेयमिव प्रभुं तेजसा वर्चसा दीप्तं सर्वलक्षणसंयुतं शङ्करानुग्रहजातं शङ्करांशसमुद्भवं पिता शङ्करनाथं योजयामास शास्त्रविदे मुग्धस्मितमुखं दृष्ट्वा सुतं मधुरचेष्टितं पितरौ नाम्नुतां तृप्तिं मधुपित्रेव षट्पदौ अथ वर्षत्रयादर्वा संसारस्य प्रदर्श
वेदाङ्गानि कुशलो धीमहि वर्षेष्टमे चतुर्वेदो बभूवाद्भुतमेधया लोकाभिशायिनी शक्तेः सकृद्दृष्टं सकृच्छ्रुतं वज्रलेपायितं बुद्धौ शङ्करस्य महात्मनः वैशेषिकानि शास्त्राणि बौद्धजैनागमानपि अद्यगीश्वरसकृच्छ्रुत्वा बालो विस्मापयन् गुरून् स ययौ जातु भिक्षार्ति गृहं विप्रस्य कस्यचित् दारिद्र्योपहते तस्मिन् भोज्यमासीन किञ्चन तेजस्विनं वटुं दृष्ट्वा गृहिणीमानसा फलम् आमलकं तस्मै ददौ बाष्पमुखेषु च तद्दारिद्र्यं तदौदार्यं दृष्ट्वा स्य करुणात्मनः शङ्करस्याद्रवच्चित्तं नवनीतं विभूष्मणा आशु सङ्ग्रहितैः श्लोकैः भक्तिपूर्णैः मनोरमैः अनुग्रहार्थम् अस्तौषीत् स लक्ष्मी करुणामयी अङ्गं हरेः पुलकभूषणम् आश्रयन्ति शृङ्गाङ्गदेव मुकुलाभरणं कमालम् अङ्गीकृतविभूषिः अपाङ्गलीला माङ्गल्यदासु मम मङ्गलदेवतायाः ಸ್ವಲ್ಪ क्षणेन क्षणेन सजनत्कारैः कनकमलकैर्गृहं कीर्णं शुभैः श्रियोदयैः कटाक्षैरिव सर्वतः अद्यावीर्येरलग्रामे पोन्नचोडतनामणि श्रीमतामस्ति तद्गेहं स्वर्णतिल्लं इति श्रुतम् अनुज्ञया गुरोतस्य निवृत्तस्य गृहं प्रति सर्वतः प्रसृता कीर्तिः विद्यावर्धिततेजसः अनुष्ठानम् अधीष्य शुश्रूषामधुरन्वहम् हृदयेन वटोरासि अमितं ब्रह्मवर्चसं मातुः सुपात्रं रुद्रायाः नित्यस्नानविधौ नदी शङ्करेणार्पिता पूर्ण स्वपदं परिमुञ्चति ईशद्वक्रपदेन सा
प्रसृता चन्द्रिके वा भूत् कीर्तिः तस्य मनोहरा तमद्भुतवटुं द्रष्टुं केरलेशः समाययौ विद्या विनय सम्पन्नं वाग्मिनां ब्रह्मचारिणं तेजस्विनं च तं दृष्ट्वा विस्मितो राजशेखरः दिव्यज्योतिरिदं राज्ये मदीये समभूयिते धन्यं मन्यमनासस्मै सोदित्सत्रिपुलं वसु विरक्तः शङ्करः किञ्चित् नादते किन्तु तर्जनं दीनेभ्यो दापयामास प्रभुर्नैव दयाद्रदीः सन्तुष्टः वटुं भूवः नत्वा तस्य च मातरम् प्रशस्ते रजमारूढः विस्मयाविष्टमानसः सर्वशास्त्रेषु विदुषः शङ्करस्य मनीषिणः नित्यानित्यविवेकोतं वैराग्यं ववृतेतरां समुद्भूतान्ततस्तेव सन्न्यासग्रहणे मतिः सम्यक् पल्लविते चूते पुष्पादिव फलोद्गतिः एकपुत्रा तु माता तत्सन्न्यासं नान्वमोदत किं कर्तव्यम् इति प्राज्ञः चिन्तयन् शङ्करः स्थितः स्नानार्थम् अवगाढस्य पूर्णां तस्य रथदाचन जग्राजननं नक्रः हाहाकारो महानभूत् विक्रोशन्ति तटे स्थित्वा मातरं पुररीमिव अब्रवीत् शङ्करो वीरः मारोऽम्बमां प्रति अनुमन्यस्व सन्न्यासं जातस्य मरणं ध्रुवं पुत्रकस्यान्ति मां याज्ञा मत्वा सानुमतिं
वत्स प्रयातायामितो मयि कर्तासि मम संस्कारम् इत्याशा हृदये धृता एवं भविष्यति कृत्वा समाश्वास्य समादरम् निवेद्य सर्वं बन्धुभ्यः दयामातर्ययाचत ततः प्रणम्य जननी गृहात् प्रस्थितमञ्जसा काषाय वाससं दृष्ट्वा व्यस्मयन्तः समे जनाः काषाय वाससं दृष्ट्वा व्यस्मयन्तः समे जनाः अथ श्रीशङ्करो दण्डि प्रतस्ते मार्गयन् गुरुम् अमृतस्याप्रये पद्मं प्रफुल्लमिव षट्पदः देवातटम् उपासीन श्रीगोविन्दयतीश्वरम् समेत्य प्रणनामासौ सद्गुरुं ज्ञानिनां वरम् न भूमिर्न तोयं न तेजो न वायुः न नेन्द्रियं वा न तेषां समूहः अनैकान्तिकत्वात् सुषुप्तेकसिद्धः तदेको वसिष्ठः शिवः केवलोकं शिवः केवलोकं शिवः केवलोकम् समेत्य प्रणनामासौ सद्गुरुं ज्ञानिनां वरम् तत्प्रसादेन शास्त्रीयं सन्न्यासं विधिपूर्वकं गृहीत्वा शङ्करो विज्ञः सच्शिष्यत्वम् उपेयिवान् अद्वैत सर्ववेदान्तान् सम्प्रदाययो गुरोः शिष्यात् श्रीगौडपादस्य श्रीगोविन्दयतीश्वराः लोकातिशायिनी मेधां वाग्विलासं नवं वयः वीक्ष्य शिष्यस्य गुरुराट् मुमुदे कृते वर्षासु नर्मदा पूरः तटं उत्क्रम्य दुर्दमः प्रावहर्जनयन् वीथिं वृषम् आश्रमवासिना गोविन्द भगवत्पादे समाधिं दृढमास्थिते श्रीशङ्करो अभिमन्त्रस्य करकं विददौ दृढः सपपौ सकलं वीरं कुम्भयोनिविवाम्बुधिं निरापद्याश्रमे सर्वे तुष्टास्तं तुष्टुभूयतिम् श्रीगोविन्दयतीन्द्रस्तु समाधेः उज्जितभारतज्ञावेदं योगसंसिद्धं मेलेतं शङ्करं यतिं किमेषः शङ्करः साक्षात् आवतीर्णः कलौ युगे वैदिकं धर्ममुद्धर्तुम् इत्यासौ संशयं ददे एकदा गुरुराह
व्ययम् उपेक्ष्य पण्डिताः शुष्कतर्केष्वेव प्रतिष्ठिताः अद्वितीयं परं तत्त्वं भगवान् बादरायणः श्रुतिभिः युक्तिभिः चापि प्रत्यपादयदच्युतं तच्चारीरकसूत्रेषु वेदान्तानां समन्वयः वेदान्तदर्शनम् एतत् तदन्यद्वैतदर्शनम् वेदान्तदर्शनम् एतत् तदन्यद्वैतदर्शनम् सम्प्रदायानभिज्ञास्तु सूत्रार्थानन्यथान्यथा यथा रुचिरयन्त्येते मिथ्या पाण्डित्यगर्भिताः शारीरकीयसूत्राणां बादरायण सम्मतम् विस्तरेण त्वया भाष्यं प्रणयेमिति मे मतिः गीतोपनिषदां चापि माण्डूक्यानां विशेषतः भाष्याणि रचनीयानि यत्र द्वैतं प्रतिष्ठितम् प्रस्थानत्रयमेतद्धि भक्त्युपासनकर्मणा यातातथेन यत्रास्ते ब्रह्मज्ञानोपयोगिता तरुणोऽसि समर्थोऽसि बुद्धिमानसि शङ्कर भाष्याणि विरचैव तत्त्वसंरक्षको भव मङ्गलं वेदरद्वीषो मङ्गलं ते गुरुर्मम अहं मङ्गलम् आशासे तव सर्वमङ्गलम् इत्युदीरितम् आरण्य श्रीगोविन्दयतीश्वरैः गुरुकारुण्यसंपृष्टः बाष्पपूर्वे क्षणो अभवत् शिरस्यञ्जलिमादाय भक्त्या श्रीशङ्करो यतिः प्रदक्ष
जडेन वा ब्रह्मणा निष्क्रियेणाहो देहेनाथ जडेन वा ब्रह्मणा निष्क्रियेणाहो देहेनाथ जडेन वा इत्येवं वाक्चले वृत्ते चण्डालं ज्ञानिनां परम् ज्ञात्वा तत्रैव यतिराट् मनीषा पञ्चकं जगौ जाग्रत्स्वप्नसुषुप्तिषु स्फुटतरा यां संविदुर्जृम्भते या ब्रह्मादि पिपीलिकान्ततनुषु प्रोक्ता जगत्साक्षिणी सैवाहं न च दृश्यमस्ति दृढप्रज्ञा यस्यास्ति चेत् चाडारोऽस्तु स तु द्विजोऽस्तु गुरुरिति येषा मनीषा चाण्डालोऽस्तु स तु द्विजोऽस्तु गुरुरिति येषा मनीषा दर्शये तत्रैव यतिराट् मनीषा पञ्चकं जगौ दर्शयित्वा प्रसन्नः स्वं दिव्यरूपं महेश्वरः अन्तर्तदेशस्तु चकितो जानवीर्ययो स शिष्यो बदरीं गत्वा मुनिभिः योगिभिः सह आचार्यो विमृशन् शास्त्रं ब्रह्मज्ञानपरो अभवत् अतः श्रीशङ्कराचार्यः गुरुं ध्यात्वा समाहितः बादरायणसूत्राणि व्याचख्यौ ललितैः पदैः अर्थानुसारिभिः शब्दैः अर्थैः शब्दानुसारिभिः सुवर्णसूत्रसन्दृढं मुक्ताहारं विभोज्ज्वलं व्यूढदृष्टान्तयुक्ताढ्यं गूढसूत्रार्थदीपकं प्रौढकाव्यप्रचोरम्यं गाढाज्ञानतमोनुदं क्वचित् शुद्धाब्धिसङ्काशं क्वचित् भास्वरसमुज्ज्वलं द्वैतविध्वंसनोदण्डं साङ्ख्यादिमतखण्डनं मण्डनं छन्दसा भूयः विद्वज्जनतपफलं गङ्गावारिसमं शुद्धं शान्तं चित्तं ऋषेरिव वाचस्पति शिरोधार्यं सरस्वत्या निकेतनं भाषाशैल्या उदार
सम्प्रदायक्रमारूढं सर्वश्रेष्ठ पुरस्कृतम् अद्वयं परमं सत्यं ब्रह्म यत्र प्रकाशितम् तद्भाष्ये गुरुः भाष्यं शङ्करो लोकशङ्करः ततः श्रीभगवत्पादो गीतोपनिषदामपि गम्भीराणि भाष्याणि निर्ममेश्वरः प्रस्थानत्रयभाष्याणि प्रेष्यते मुनिसन्तमाः सन्तुष्टिं परमां प्राप्तः शशंसुतरुणं यतिम् अहो भाष्यम् अहो भाष्यम् अहो भाग्यम् अहो श्रुतिः इत्थं तत्र महानासि सम्भ्रमो मुनिसंसदे तदशंसा गृहीतात्म प्रत्ययो यतिराट् पुनः वाराणसी प्रवेशो सशिष्यः तृप्तमानसः दिगन्तव्याप्त सत्कीर्तिं श्रीशङ्करयतीश्वरम् शुश्रूषितं पुनः शिष्याः नानादेशेभ्य आययुः तन्मानसप्ररूढं श्रीशङ्करार्य पदाम्बुजम् हंसा एव फलं प्रीताः यथा कामं शिशेभिरे पुण्ये भागीरथीरे भाष्याणि प्रत्यहं गुरु शिष्यानध्यापयन्नासि वेदव्यास इवापरः तमांसि वंशयन्तेषु द्योतयन् दर्शने गतिं तेजांसि भास्करो लोकेष्विव संक्रामयन् बहवो प्रवृत्ते सूत्रभाष्यस्य पाठने बादरायणः वृद्धविप्रविवागद्य श्रवणेषु समाविशत् सङ्गत्यादिकथा पूर्वं सूत्रव्याख्यानकौशलम् हृदयेनाभ्यनुज्ञातं श्रुत्वासौ मुमुदेतराम् तेन चोत्थापिताः शङ्काः श्रुतिसूत्रात्रयोजने सर्वाभिरतिशयेन वीरवाण्या समाहिताः उदतिष्ठं महातेज विप्रलिङ्गजटाधरः आत्मानं दर्शयन् दण्डीधरन् कृष्णमृगध्वजम् ससम्भ्रमं समुत्थाय सशिष्यः शङ्करो यतिः भद्राञ्जलिपुरःतस्थौ नेत्राभ्यां पिबन्दिव अथ विस्मापयन् वेदव्यास प्रोवाच शङ्करम् ज्योत्स्नामिव किरन् दन्तकान्तिभिः सस्मितं वचः वत्सत्वम् अभिजानीषे मदीयं गूढमाशयम्
मुनौ श्रीशङ्करघातदा पूर्वाज्ञां स्मारितो योगी कृत्य शेषम् अचिन्तयत् वित्पत्तल्लजसाकायं भाष्यप्राचुर्यसिद्धये अपेक्षमिति मन्वानः सस्मारसकुमारिलं भट्टपादगिरिख्यातं मीमांसकदुरन्धरं तं द्रष्टुमुत्सुकः प्रायात् प्रयागं शङ्करो यदि हे कुमारिलस्तु धर्मात्मा वर्षयामर्मठो बुधः मतं बौद्धगुरो शित्वा गुरुद्रोहम् अमन्यता तुषानलप्रविष्टं तं तन्निष्कृतिविधित्सया ददर्श शङ्कराचार्यः साक्षात् धर्मम् एवापरम् आचार्यस्याशयं सर्वं श्रुत्वोवाच कुमारिलः भगवन्नास्ति मे भाग्यं त्वत्सेवा धन्यता भवत् अस्ति मे शिष्यमूर्धन्यो विश्वरूपं बहुश्रुतः माहिष्मतीपुरे वेदमण्डनः पण्डितोत्तमः समीमांसकमूर्धन्यो जितश्चेत् सर्वमीशितं तव सेच्यति कार्याणां सिद्धिस्तेन भविष्यति इत्युक्तो परतं शान्तम् अभिनन्द्य यतीश्वरः श्रीब्रह्माहिष्मते प्राग सशिष्यः कुतुकीदृशम् आसाद्य पुरीं रम्य विश्वरूपं ददर्श सः उपासितं विपश्चिद्भिः शिष्यैश्च ब्रह्मचारिभिः ससम्भ्रमं मतोत्थाय प्रणतं तं द्विजोत्तमं जगाद स्वागमोदेशं स्वयमानो यतीश्वरः वादं शास्त्रेषु सूर्यः हर्षेणैवामोदत नोत्सहेन समाहूतो योद्धुं कोरणपण्डितः परेद्युः अभवद् मातः विश्वरूपायदीशयोः कर्मैव मोक्षहेतुः स्यात् ज्ञानमेवाग्निनोः विश्वरूपस्य भार्याभूत् मध्यस्थाबुध संसदि भारती भारती साक्षात् सर्वशास्त्रेषु पारगा वारयुद्धं समारब्धं परस्परहीशया न कथं समानाभिः युक्तिभिः सूरिसिंहयोः अपूर्वाश्रुतां दृष्ट्वा तयोः पाण्डित्यवैखरी व्यस्मयन्तः सरोमाञ्च समवेत विपश्चितः वादकप्रवृत्तो ಹೋಯ್ತು ಅಲ್ಲಿ
अपूर्वाम् अपूर्वाम् अश्रुतां दृष्ट्वा तयोको पाण्डित्यवैखरीं व्यस्मयन्त सरोमाञ्चः समवेता विपश्चितः वादः प्रवृत्तते काञ्चित् दिवसां सततं तयोः अक्षयै ఇలా రాగానే పోయితాం సారీ विश्वरूपस्य भार्याभूत् मध्यस्था भूतसंसदि भारती भारती साक्षात् सर्वशास्त्रेषु पारगा वादयुक्तं समारब्धं परस्परजिगीषया न कथं समानाभिः युक्तिभिः सूर्यसिंहयोगो अपूर्वाम् अश्रुतां दृष्ट्वा तयोगो पाण्डित्यवैखरीं व्यस्मयन्त सरोमाञ्चः समवेता विपश्चितः वादः प्रवृत्ते काञ्चित् दिवसान् सततं तयोः अक्षयैः युक्तिसङ्गातैः अक्षुण्यैः विशिखैः व्यवर्ततैर्यदीशस्य प्रभावालरवेदिव अक्षीयत प्रवृद्धस्य मण्डनस्य रवेदिव आद्ये अभियोगसामर्थ्यं द्वितीये रक्षणात्मकम् मण्डनस्य तृतीये सर्वं कर्मम् अजायत जितोऽस्मि अब्रवीदन्ते निस्तेजा मण्डनः सुधी ओमिति प्रतिदद्वानोऽसौ भारतीः पत्युः पराजया खिन्न विदुष्योपयभारती अर्धाङ्गीत्याद्वया वादातं यतिना परम् ततः प्रवृत्ते वादो विस्मृतो विस्मयावहः अन्ते पराजिता देवी प्रणनाम जगद्गुरुं बद्धाञ्जलिपुटघातस्थौ विश्वरूपोदनं मया गिरा विज्ञापयामास श्रीशङ्करयतीश्वरम् गुरो यतीन्द्र सर्वज्ञ प्रक्षीणं मामकं तमः अद्वये रमते चित्तं ब्रह्मणि स्वस्तकर्मणि विरक्तोऽस्मि समस्तेषु क्षेत्रधारगृहादिषु शरणं त्वां प्रपन्नोऽसि शिष्यं मां स्वीकुरु प्रभो नव्यरुन्दपतिं साधि सन्न्यासे कृतनिश्चयम् प्रातिकूले विनह्नन्ति पत्युरेच्छाकुलस्त्रियः विधिवत्सोदसन्न्यासो मेघमुक्त इवायमा सुरेश्वरादिकः प्राप्तो विरेजे पूर्वतोऽधिकम् अत शिष्यैः सह प्राप्तः श्रीशैलं शङ्करो
ಶಿವಶಕ್ತಿ ಅಲ್ಲ ಸಾರಿ कलाभ्यां ಕಲಾಭ್ಯಾಂ चूडालङ्कृत शशिकलाभ्यां निजतरफलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्याम् अस्तोत्रत्रिभुवन शिवाभ्याम् वृत्तिपुनर्भवाभ्याम् आनन्दस्फुरदनुभवाभ्याम् नतिरियम् आनन्दलहरी रूप निस्ससार सरस्वती उपासती रे कृष्णायाः रम्ये करुणता सुमयिः कुर्वन्नादिगमाचार्यः चित्तहारिणी वारिणी पश्यन् कानन सौभाग्यं ध्यायन् सर्वेश्वरं शिवम् अध्यापयंश्च तान् शिष्यान् कञ्चित् कालं विनाय सः वादार्थमुद्धता तत्र प्राप्तः कापालिकादयः क्रूराः पराजिताः सर्वे गुरुणा गुरुयुक्तिभिः वादे जितस्तु दुर्मेधाः कश्चित् कापालिकादमः मनसा अचिन्तयद्घोरं कर्म कर्तुं यदीशितुः अन्येभ्युः चन्नवेषेषु आगतो विनयोक्तिभिः होतुं भैरवसंप्रीत्य ययाचे श्रीगुरोः शिरः अङ्गीचकार भगवान् वैराग्यस्य महानिधिः देहे अभिमानकहस्तस्य यस्येदं कर्तृणं जगत् आत्मा रामस्य विदुषः शरीरे का भवेत् स्पृहा पयःपानेन तृप्तस्य का वाञ्छा लवणाम्बसे श्वः प्रभाते अहं एकाकी तिष्ठामयदेव भैरव मम शिष्यैः अदृष्टः त्वं निःशङ्कं मे शिरोहर इत्युक्तो योगी सर्गेण भैरवो भैरवस्वनम् असन्निष्टस्य संसिद्धिं मन्वानो दुर्मतिर्ययो परेयुः सर्वशिष्येषु प्रयातेषु नदीं प्रति इत्युक्तो योगिवर्येण भैरवो भैरवस्वनम् इत्युक्तो योगिवर्येण भैरवो भैरवस्वनम् असन्निष्टस्य संसिद्धिं मन्वानो दुर्मतिर्ययो परेद्युः सर्वशिष्येषु प्रयातेषु नदीं प्रति निर्वातदीपवद्योगी समाधौ अचलः स्थितः यस्य नेत्रस्ततो दृश्यं
करकालैको गुरुं पद्मपादक समागच्छन् दैवाकं प्रेक्ष्य सत्वरं नारसिंहेण मन्त्रेण स्तम्भयामास ಕೆಳಗಡೆ ಬರ್ಬೇಕಮ್ಮ. ನಾರಸಿಂಹೇನ ಮಂತ್ರೇಣ ಸಂಭಯಾಮಾಸ ಭೈರವಂ. नारसिंहेण मन्त्रेण संभयामास भैरवम्. आहाकारस्वभूतुच्चैः शिष्याश्च त्वरयाययुः निवृत्तो भैरवः सर्वैः लज्जितो निर्गतो द्रुतम्. श्रीमच्छङ्करयोगीन्द्रः समादेवे विरतः शनैः नरसिंहस्तुतिं चक्रे शान्तः शान्तश्च निर्ममः. श्रीशैलात् श्रीमत्पयोनिधि निकेतन चक्रपाणे भोगीन्द्रभोगमणिराजित पुण्यमूर्ते योगीश शाश्वत शरण्य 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 भवादिपोद लक्ष्मी नृसिंह मम देहि करावलम्बम्. नरसिंहस्तुतिं चक्रे शान्तः शान्तश्च निर्ममः. श्रीशैलात् प्रस्थितो योगी शिष्यैः परिहृतः समैः ग्रामीणान् बोधयन् धर्मं गोकर्णाभिमुखो ययौ स्थापयन् वैदिकं धर्मं ज्ञापयन् शास्त्रपद्धतिम् आपयन् दुर्मतः श्रद्धा कापयन् देवतास्तुतिम्. प्राप्य गोकर्णमम्बोधेः शीतवादेन सेवितः निनायाकानि सन्तुष्टः सेवमानो महाफलम्. ततो मूकाम्बिका क्षेत्रं वन्द्येनैव यताययौ वर्णयन् ऐश्वरीलीलां वीक्ष्यारण्यस्य वैभवम्. मार्गे दर्शयोगीन्द्रः दम्पती शिशुं मृतं निधाय करुणं रुदन्तौ बन्धुभिर्वृतौ कोमलं हृदयं तस्य द्रुतं तौ पश्यतो मुनेः सदयं तेन संस्पृष्टः बालः सञ्जीवितो अभवत्. तस्मिन् तस्मिन्नुज्जीविते सर्वैः हर्षोद्रेकेण पूजितः. तेषां हर्षेण सम्पृष्टः सम्प्रापक्षेत्रमूर्जितम्. भेरीमृदङ्गनिर्घातैः मेघगर्जितडम्बरैः प्रतिध्वनितम् अम्बायाः विवेश
रञ्जनीं शम्भोः मूकदानव भञ्जनी शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वाम् आराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति स्तौषि तत्सगम्भीरैः ಅಸ್ತೌಷಿ ಇದೆ ಮಾಮಿ अस्तौषि तत्तगम्भीरैः अम्बिका बन्धुरैः पदैः चित्तस्य रञ्जनी शम्भोः मूकदानव भञ्जनी तत्रैः अर्चितः सद्भिः देव्या माहात्म्यमुद्गिरन् शम्भोरर्धशरीरस्य तत्त्वं प्राकाशय प्रभुः शिवक्षेत्रम् अथ प्रायात् गुरुः श्रीबलिनामकम् भव्यशिल्पकलारम्यं प्रविवेश शिवालयम् तुष्टावाशु कृतश्लोकैः भक्तिसारैः मनोरमैः अभिषिञ्चन्निवेशानं गङ्गाजलसमयैः शुभैः महादेव शम्भो गिरीश त्रिशूलं त्वयिदं समस्तं विभातीति यस्मात् शिवादन्यथा दैवतं नाभिजाने शिवोऽहं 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 शिवोऽहम् अभिषिञ्चन् निवेशानं गङ्गाजलसमैः शुभैः प्रत्यबुधः कश्चित् सपुत्रः शङ्करं गुरुं प्रणम्योवाच भगवन् बालोऽयं कृपयेष्यता संस्काराः क्रमेणास्य मया कृताः एकान्तप्रियतामस्य ज्ञातुं न प्रभवाम्यहम् श्रुतिपासेन जानीते दत्तं किञ्चित् निषेवते शास्त्रमिच्छति सेन जानीते दत्तं किञ्चन निषेवते शास्त्रमिच्छति नायेतुं विग्रहैः शब्दैस्तु भाषते अन्तवत् जडवच्चैव मूकवच्चास्य वर्तनम् इत्येवमुक्तो गुरुना बालकं तमवैक्षत कस्त्वं भो जडताकैष्यन्मयुक्तयतीश्वरः बालकस्त्वञ्जलिं बद्ध्वा तमुवाच निरर्गलम् अहम् अस्मि परं ब्रह्म क्षुत्पिपासेन मे क्वचित् चैतन्यैकस्व
स्वप्नतुल्यं भवेत् स्वप्नतुल्ये जगत्यस्मै व्यवहारेण किं फलम् इत्युक्त्वा दण्डवद्भूमौ प्रणनाम गुरोरः विदाचार्ये च तच्छ्रुत्वा निमग्ना विस्मयाम्बुधौ शङ्करः सस्मितः तस्य पितरं प्रत्यभाषत वेद्ययं परमं तत्त्वं हस्तस्थामलकं यदा प्रारब्धकर्मशेषेण प्राप्तो मानुष्यकं पुनः अनेन होमयोगस्य विद्वन्नस्ति कुटुम्बके अनुगच्छतु मामेषः यदि त्वम् अनुमन्यसे ज्ञानिनानेन पुत्रेण कृतार्थं वकुलं द्विज एवमुक्तः स पुत्रस्य मुखं प्रेक्ष्य चिन्तय गच्छामीति गीतं दत्त्वा स बालः प्राणमद्गुरुं हस्तामलकनाम्नासौ गुरुणा करुणात्मना सम्प्राप्तानुग्रहो नीतः पिता श्वश्रुमुखो अभवत् सुरेश्वरादिभिः शिष्यैः ययौ श्रीशङ्करो गुरुः शृङ्गेरी सुरेश्वरादिभिः शिष्यैः ययौ श्रीशङ्करो गुरुः शृङ्गेरीं तत्र श्रीशारदा सुप्रतिष्ठिता श्रीशारदा सुप्रतिष्ठिता श्रीशारदा सुप्रतिष्ठिता हस्तामलकनाम्नासौ गुरुणा करुणात्मना सम्प्राप्तानुग्रहो नीतः पिता श्वश्रुमुखो अभवत् सुरेश्वरादिभिः शिष्यैः ययौ श्रीशङ्करो गुरुः ಸೇರಿಸ್ಕೋಬೇಕು सुरेश्वरादिभिः शिष्यैः ययौ श्रीशङ्करो गुरुः शृङ्गेरीं ಸುರೇಶ್ವರಾದಿಭಿः ಶಿಷ್ಯೈः ಯಯೌ ಶ್ರೀಶङ्ಕರೋ ಗುರುः ಶೃङ्ಗೇರಿ तत्र तेन श्रीशारदा सुप्रतिष्ठिता श्रीशारदा सुप्रतिष्ठिता श्रीशारदा सुप्रतिष्ठिता देशिकेन्द्रस्य शिष्यो गिरिर्नाम गुणाधिकः एकभक्तिः शिशेवेदं सद्गुरुं सततोत्थितः शालयिष्यन् गुरोर्वस्त्रं प्रायायङ्गातरङ्गिनीं पाठकाले च सम्प्राप्ते किञ्चिरे
ಮಂದಬುದ್ಧಿ ಹೆಂಗಿರುತ್ತೆ? ಮಂದಬುದ್ಧಿ ಯಾರು ಮಂದಬುದ್ಧಿ? ಯಾರು? ತೋಟಗಾರರಿಂದ ಅವ್ರು ನೆನೆಸ್ಕೊಂಡಿದ್ದಾರೆ ಇಲ್ವಾ? ನಮ್ಮ ಗುರುಗಳು ಹೇಳಿದೆಲ್ಲ ಜ್ಞಾಪಕ ಬರ್ತಾ ಇದೆ. ಮಂದ ಬುದ್ಧಿ ಮಂದ ಬುದ್ಧಿ ಏನು? ಮಂದ ಬುದ್ಧಿಗೆ ಅಂತ ಹೇಳೋದಕ್ಕೆ ಬದಲು ಅದನ್ನೊಂದು ನಿಧಾನವಾಗಿ ಸಾಫ್ಟ್ ಆಗಿ ಅದನ್ನು ಮಾಡಿದ್ವಿ, ಆಯ್ತಾ? ತಪ್ಪೇನಿಲ್ಲ ಅಂತ ಹೇಳಿದ್ರೇನು, ಅದು ನಮ್ಮ ಸಾವಿತ್ರಿ ಗುರುಗಳು ಹೇಳಿದ್ದನ್ನು ಅದೆಲ್ಲ ಆ ಜ್ಞಾಪಕ ಅದೆಲ್ಲ ಬರ್ತಾ ಇದೆ. ಅದನ್ನು ಯಾವುದು? ಪದ್ಮ ಪಾದ ಘಾತದ ಸ್ಮಿತ್ವ ತಿರ್ಯ ಕುಟ್ಯಂ ಮರೋಗರ ಮಂದ ಬುದ್ಧಿ ಗಿರಿತಸ್ಯ ಯತ್ತಂ ಅಧ್ಯಯನಂ ತ್ವಿತಿ ತಸ್ಯೇಂಗಿತಂ ಗುರುಃ ಜ್ಞಾತ್ವಾ ಶಮಯಂ ತದಹಂ ಹೃದಯಂ ಅನುಜಗ್ರಾಹ ವಿದ್ಯಾಭಿಃ ಗಿರಿಂ ಯೋಗಬಲಾತ್ ಪ್ರಭುಃ ಯೋಗ ಸಂಕ್ರಾಂತ ವಿಜ್ಞಾನಕ ಸವಿರಿ ತೇಜಸ ಯೋಗ ಸಂಕ್ರಾಂತ ವಿಜ್ಞಾನಕ ಸವಿರಿ ತೇಜಸಾವಲನ್ನೇ ಶಾಲಿತಂ ವಸ್ತ್ರಮಾದಾಯ ಪ್ರಾಪ್ತಃ ಶಂಕರ ಸನ್ನಿಧಿಂ ತುಂಗಾಭಂಗ ಸಮೈಃ ಪದೈಃ ನಿರರ್ಗಲ ವಿನಿರ್ಗತೈಃ ಸರ್ವಶಾಸ್ತ್ರಾರ್ಥ ಗಂಭೀರೈಃ ಕೀರ್ತಯನ್ ಬ್ರಹ್ಮ ಶಾಶ್ವತಂ ವಿದಿತಾಖಿಲ ಶಾಸ್ತ್ರ ಸುಧಾ ಜಲಧೇ ಮಹಿತೋಪನಿಷತ್ಕಥಿತಾ ಸಲಿಲೆ ಹೃದಯೇ ಕಲಯೇ ವಿಮಲಂ ಚರಣಂ ಭವಶಂಕರ ದೇಶಿಕ ಮೇ ಶರಣಂ ಭವಶಂಕರ ದೇಶಿಕ ಮೇ ಶರಣಂ ಭವಶಂಕರ ದೇಶಿಕ ಮೇ ಶರಣಂ. ಸುಭಗೈರ್ನೃತ್ತೈಃ ಲಲಿತಾಕ್ಷರಗುಂಬಿತೈಃ ಪ್ರಶಂಸನ್ ಗುರುಕಾರುಣ್ಯಂ ಧನ್ಯತಾತ್ಮನೋ ರಮಮಾನಃ ಪರಾನಂದೇ ರಮಮಾನಃ ಶನೈಃ ಕ್ಷಮಾಣೋ ಗುರುಂ ಭಕ್ತ್ಯಾ ವವಂದೇ तं ದಯಾನಿಧಿಂ ತದದ್ಭುತಂ ಅಸಂಭಾವ್ಯಂ ಗಿರೇಃ ಕರ್ಮ ವಿನೋದನಂ ಸತೀತ್ಯಾ ವೀಕ್ಷ್ಯತೆ ಸರ್ವೇ ಬಭೂವುಃ ಮೂಕವಿಸ್ಮಿತಾಃ ಸಂಪ್ರೀತಃ ಷೋಡಶೈರ್ನೃತ್ತೈಃ ಶ್ರೀಮಚ್ಛಂಕರ ದೇಶಿಕಃ ಆಜುಹಾವ ಪ್ರಿಯಂ ಶಿಷ್ಯಂ ತೋಟಕೃತ್ಯಾಖ್ಯಯಾ ಗಿರಂ ಪದ್ಮಪಾದಾದಯಃ ಶಿಷ್ಯಾಃ ಆಚಾರ್ಯ ಪ್ರೇರಿತಾ ಬುಧಾಃ ಪ್ರಣನ್ಯುಃ ಕಾಂಚನ ಗ್ರಂಥಾನಿ ವೇದಾಂತಾರ್ಥ ಪ್ರಕಾಶಕಾನಿ ತೈತ್ತಿರೀಯಸ್ಯ ಭಾಷ್ಯಸ್ಯ ಬೃಹದಾರಣ್ಯಕಸ್ಯ ಚ ಪ್ರಶಸ್तं ವಾರ್ತಿಕಂ ಚಕ್ರೆ ಪಂಡಿತೇಂದ್ರಃ ಸುರೇಶ್ವರಃ ತಥಾ ನೈಷ್ಕರ್ಮ್ಯ ಸಿದ್ಧಿಂ ಚ ತತ್ಪ್ರಣೀತಾಂ ಯತೀಶ್ವರಃ ವೀಕ್ಷ್ಯ ವಿದ್ವದ್ಭಿಃ ಲಾಲನೀಯಾಂ ಸ್ವಮೂರ್ತಸೋ ತತ ಶ್ರೀ
क्षणं स्थितः किञ्चित् सम्भाष्य सादेहं व्यसजत् कर्म संशयात् अदृष्ट्वा कमपि प्राप्तं दायादं शङ्करो यतिः मात्रानुभूतकष्टान्यपि अनुचिन्त्य शुश्रूषसः आस्तां तावदियं प्रसूतिसमये दुर्वारशूलव्यतः नैरुच्यं तनुशोषणं मलमये शय्या च संवत्सरे एकस्यापि न गर्भभारभरण एकस्यापि न गर्भभारभरण क्लेशस्य यस्यापि क्षमो दातुं निष्कृतिम् उन्नतो वितनयः तस्मै जननी नमः मात्रानुभूतकष्टान्यपि अनुचिन्त्य शुश्रूषसः जनन्या अन्त्यसंसारं कर्तुं तेनाधितापि अङ्गे चक्रुबुधायया विवेकविदुरासमे गत्यभावातु संसारं स्वयं कर्तुं येषसः अग्निमपि अददुनामि अहोनोग्यम् अयन्त्रितम् पाणिन्दमोऽग्निमुत्पाद्य प्रोदादो ईश्वरो गुरुः तथा जननी देहं विधिवत् मन्त्रपूर्वकम् शशाप मुनिरुद्विग्नो ग्रामस्तान् ब्राह्मणनृपान् श्रौतकर्माण्य कुर्वाण वेदभाग्य भविष्यत अतनिष्कर्म्य योगीन्द्रः ग्रामात् केरलभूमिषु विजहारैकगो ब्रह्म ध्यायन् शिष्यनिरीक्षया सुरेश्वरः पद्मपादः हस्तामरगतोडगौ चत्वार इव वेदास्ते तुष्टुः प्राप्य शङ्करम् वेदां गोपाङ्गसदृशाः यतिनो तपस्विनः अन्विषन्तः समाजग्मुः सेवितुं तं जगद्गुरुम् आज्ञां च स्वगुरोः स्मृत्वा प्राप्तकालं यतीश्वरः प्रतस्ते वैदिकं धर्मं प्रतिष्ठापयितुं पुनः आदौ रामेश्वरं गत्वा स्तुत्वा विजेश्वरं शिवं पूर्वं केनाभिरब्धं कर्म प्रारभतात्मवान् केरलं चादगो कर्णं कर्णाटं द्राविडं ददा
वादिनः चार्वाकान् बौद्धजैनांश्च साङ्ख्यान् वैशेषिकांस्तथा योगिनो जैमिनीयांश्च पराजित्ये जगद्गुरो सर्वत्र जनतां दृष्ट्वा गुरो ललितया गिरा प्रोवाच सुखबोधार्थं सर्वेषां हितकाम्यया नाहं प्रवर्तये नूनं धर्मं स्वेन प्रकल्पितम् ऋषिभिः दर्शितो मार्गो ज्ञाप्यते पुरातनैः वेदः प्रमाणं सर्वस्य श्रेयः प्रेयोनुगामिनः इहामुत्र सुखं तस्य विनिपातो न जानुचित् एकं ब्रह्म परं सत्यं द्वितीयं नास्ति किञ्चन हरिः शक्तिः शिवश्चेति ब्रह्मणो रूपकल्पना अनुमोदामहे सर्वं मदम् आस्तिक्य भूषितं न किञ्चित् प्रतिषेधामः सर्वोऽपि आत्मेति हेतुना कर्म चोपासना भक्तिः त्रयं परमपावनम् इष्यते चित्तशुद्ध्यर्थं ततो ज्ञानं प्रजायते विद्यायामधिकारोऽस्ति सर्वेषां नात्र संशयः धर्मशास्त्रानुसारेण प्राप्तिमार्गस्तु विद्यते परमार्थे अपि चाद्वैते संसारोद्वैतपूर्वकः चातुर्वर्ण्यं ततो लक्ष्यं व्यवहारानुवर्तिना सम्प्रदायैराचार्यैः रक्षितं परमं धनं विनियुञ्जे सुखार्थं गोमदीयं नास्ति किञ्चन इत्यादि वचनैः वाग्भिः वशीकृत्याखिलं जगत् वैदिकं स्थापयामास स्वधर्मं निमितो स्मृतम् पञ्चायतन पूजां च प्रावर्तयत स प्रभुः कर्मणाम् ईश्वरैकत्वं बोधयन् वेददर्शिनाम् इत्थं स भारते राष्ट्रे चरणाभ्याम् अनारतं चरित्वा वैदिकं धर्मं स्थापयामास सुस्थिरम् बहून् प्रकरणग्रन्थान् प्रणिनाय महामनाः सुखबोधाय शास्त्रस्य तत्त्वं विज्ञानमिच्छताम् भक्तितत्त्वं प्रधानानि स्तोत्राणि च कवीश्वरः गुणालङ्कारशोभिनि शिवैः प्रथितवान् पदैः ततः काश्मीरकान् गत्वा पराजित्याखिलान् बुधान् सर्वज्ञपीठमारूढः सर्वज्ञः शुशुरेतराम् अतः शिष्यान् समुद्दिश्य प्रोवाच शुभदर्शनः
गुरुभिः यदा तत्सर्वं सात्वनुष्ठितम् अयं च वैदिको धर्म भारते तिष्ठतु स्थिरम् इत्याशयेन वः किञ्चित् अनुशास्मि शुभव्रताः प्राणमया शारदापीठं शृङ्गेर्यां स्थापितं खलु सुरेश्वरः परं कार्यं तदधिष्ठाय निर्वहेत् द्वारकायां ಬದರ್ಯ ದ್ವಾರಕೆಯಲ್ಲಿ ಬದರ್ಯ ಬದರಿ ಹೆಂಗಿರುತ್ತೆ ಹಣ್ಣು ಥರ ಸಾವಿತ್ರಿ ಮಿಸ್ ಹೇಳಿ ದ್ವಾರಕಾಯಾಂ ಬದರ್ಯಾಂ ಜಗನ್ನಾಥ ಪುರೇ ತಥಾ ಸ್ಥಾಪನೀಯ ಮಠಾ ಏವಂ ಭಾರತೆ ದೀಕ್ಷದುಷ್ಟಯೇ ಪದ್ಮಪಾದವತ್ತೋಡಗಶ್ಚ ಹಸ್ತಾಮಲಕೈತ್ಯಮಿ ತ್ರಿಮೂರ್ತಯಃ ವಿವೈದೇಷು ಪ್ರಕಾಶಾಂತಂ ಯದಾ ಕ್ರಮಂ ಯದಾಗಮೇವಂ ಅನ್ಯತ್ರ ವ್ಯಾಖ್ಯಾನಾಧ್ಯಾಪನಾದಿಭಿಃ ವೇದಾನಾಂ ರಕ್ಷಣೆ ಸದಧ್ವನಿಯೇ ಸಂಪ್ರದಾಯಃ ಸದಾ ಪಾಲ್ಯೋ ಗುರು ಶಿಷ್ಯ ಕ್ರಮಾಗತಃ ರಮಧ್ವಂ ಅದ್ವಯೇ ಸಚ್ಚಿದಾನಂದ ಪರಮಾತ್ಮನಿ ಶುದ್ಧಚಿತ್ತೈಶ್ಚ ಯುಷ್ಮಾಭಿಃ ಬಹುಧಾ ಸೇವಿತೋಸ್ಮ್ಯಹಂ ಮಂಗಳಂ ಗುರುದೇವಃ ಸರ್ವೇಷಾಂ ಪ್ರಭುರದ್ವಯಃ ಅಭಿಧಾಯೇತಮಾಚಾರ್ಯೋ ವಿಸಸಜ್ಜಾಖಿಲಾಯತೀನ್ ಬಾಷ್ಪಪೂರ್ಣಃ ಶಿಷ್ಯಾಃ ನಿರ್ಜಗ್ಮುಃ ಗುರುಶಾಸನಾತ್ ಅದರ್ಶಿ ಶಂಕರಾಚಾರ್ಯಃ ವದರಿ ಪ್ರಾಪ್ಯಕಾಮಿಚಿತ್ ವಿನಾನಿ ನ್ಯವಸತ್ ತತ್ರ ಧ್ಯಾಯನ್ನಾರಾಯಣಂ ವಿಭುಂ ತತಃ ಕೇದಾರಮಾಚಾರ್ಯಃ ಪ್ರಯಯೌ ಸಯದೃಚ್ಛಯಾ ಬ್ರಹ್ಮಾದಿದೇವತಾಯಾಜ್ಞಾಂ ಸಮ್ಮಾನ್ಯ ಸ ಗುರುತ್ತಮಕಾಂ ಪರಂ ಸಮಾಧಿಂ ಆಸಾಯ ಬ್ರಹ್ಮನಿರ್ದಿಷ್ಟಮಾನಸಃ ದೇಹಂ ವಿಸೃಜ್ಯ ದೇಹಂ ವಿಸೃಜ್ಯ ದೇಹವನ್ನು ಅಲ್ಲಿ ಏನ್ ಮಾಡ್ತಾರೆ ಅಲ್ವಾ? ಇದು ನಾವು ಯಾವುದು ನಮ್ದು ಏನಾಗ್ಲಿ ಹೇಳ್ತಾರೆ ಅಂದ್ರೆ ಅದು ಅವರೇ ಹೇಳೋದು ಗುರುಗಳೇ, ಆಯ್ತಾ? ದೇಹಂ ವಿಸೃಜ್ಯ ಭಗವಾನ್ ವಿಸೃಜ್ಯ ಭಗವಾನ್ ಸ್ವಸ್ವರೂಪೇ ವ್ಯವಸ್ಥಿತಃ ಚರಿತ್ರಮೇತತ್ ಪ್ರಹಿತಂ ಜಗದ್ಗುರೋ ವಹಿತ್ರಮಾಢ್ಯಂ ತರತಾಂ ಭವಾಹುತಿಂ ಪವಿತ್ರಮಂತ್ರಂ ಜನಚಿತ್ತಶೋಧಕಂ ಪಡನ್ನವಾಪ್ನೋತಿ ಶಮಾಧಿ ಸಂಪದಂ ನಮಸ್ತೆ ಶಂಕರಾಚಾರ್ಯ ಭಗವತ್ಪಾದಮೂರ್ತಯೇ ದಿಗಂತಾಕ್ರಾಂತ ಶುಭ್ರಶ್ರೀ ಚಂದ್ರಿಕಾ ಸ್ವಚ್ಛಕೀರ್ತಯೇ ನಮೋಸ್ತು
वृक्षम् आघ्राय मोदन्ते विद्वांसो विश्ववर्तिनः द्वात्रिंशवत्सरात् गीदृक्ते कृतिवैभवम् सर्वज्ञः शङ्करोऽसि त्वां नमस्कुर्मो यदा बलम् सर्वज्ञः शङ्करोऽसि त्वां नमस्कुर्मो यदा बलम् सर्वज्ञः शङ्करोऽसि त्वां नमस्कुर्मो यदा बलम् रङ्गनाथाभिरः कश्चित्